श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीनारायणाष्टकम्। वात्सल्यादभयप्रदान समयादार्तीर्ति निर्वापनात् औदौर्यादगशोषणादगणितश्रेय पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामेते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च करिराद् पाञ्चल्यहल्याद्रुवः प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तमसुरं तत्राविरासीद्वरिः वचस्तस्य विदारयन्निजन कैर्वात्सल्यमापादयन् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणोऽय मनगो रक्षो भयादागतः सुग्रीवानय पालयैनमधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भोसुराः पाल्यन्तामीति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मौबैशीरिति यस्य नक्रहनने चक्रायुधः श्रीधरः अर्थत्राणपरायणः स भगवान् नारायणो मे गतिः भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनादपहयतां भो रक्ष मामातुराम् इत्युक्तोक्षयवस्त्र संवृततनुं यो पालय द्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः पादाब्जनकोदकं त्रिजगतां पापोदविध्वंसनं यन्नामां कृतपूरकं च पिबतां संसारसन्तारकं पाषाणोऽपि यज्ञपद्मरजसा शापान्मुनेर्मूर्छितः आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरम् उत्तमासनगतं चौत्तानपादिर्ध्रुवः दृष्ट्वा तत्सममारुरुक्षरदुतो मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रि सिंहासनम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः कावेरी हृदयाभिरामपुल्किने पुण्ये जगन्मङ्गले चन्द्राम्बोजवती तटे परिसरे धात्रा समाराधिते श्रीरङ्गे भुजकेन्द्रभोगशयने शेते सदा यः पुमान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्ता विषण्णा शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति इति श्रीनारायणाष्टकं समाप्तम्।